अपवित्रं पवित्रो भवन्तु। हॅलो। व्यासाय नमो नमः। महर्षि व्यासाय नमो नमः। भगवान कश्यपाय नमो नमः। व्यासाय नमो नमः। महर्षि व्यासाय नमो नमः। भगवान कश्यपाय नमो नमः। शुभं करोति कल्याणम् आयुरारोग्यं वर्धनं सर्वशत्रुविनाशाय दीपं दीपो नमो नमः। नमो तस्य भगवतो अर्हतो सम्मा सम्बुद्धश्री मनुगुहराज चरणकमल भक्ति अनुरागः धर्ममूर्ति धर्माय अवतारः अग्रकुल विश्वविख्यात मुकुटमणि सद्विद्या विनोदेन कृतकीर्ति विस्तारः तस्य बुद्धं चरणं शरणं प्रपद्ये। श्री निषाद विषाद भंजन सकल शुभ फलदायकं कर्णधारे दुख निवारे त्यों लोक तव यश गायकं पतवार एक कर अमर राजे सुंदर सायकं सुरसर किनारे सिंह द्वारे जयति जय अधिनायकं गुहिराचरणकमलेभ्यो नमः। महर्षि वेदव्यासाय नमः। भगवान कश्यपाय नमो नमः। नमस्तुते किरातवीर विश्वतं धनुर्धरं विश्वगुरुहृदयं नमामि कूलगौरवम् अखण्डभूतराजरे प्रचण्ड शिव भजाम्यहं समूलजीवदयानिधे सहस्रकोटिवन्दनं वेदव्यास सद्गुरुं त्रिकालदर्शि कश्यपं नमो नमः। सभी देवी देवताओं का आवाहन कर लीजिए, सबका स्मरण कर लीजिए, सबका ध्यान कर लीजिए, माता पिता का ध्यान कर लीजिए, सबका नाम ले लीजिए। बुद्धं सहिताय सर्वे निषाद महापुरुषः आह्वयामि स्थाप्यामि पूज्यामि पूजार्थं रक्षार्थं च मम कृतो इहागत गृहाण त्वं पूजा यज्ञ च रक्ष मे। बाएं हाथ। शान्ति गुं शान्ति पृथिवी शान्तिरापः शान्तिरोदयः वनस्पतयः शान्तिः विश्वदेव शान्तिः शान्तिरेव क्षमा शान्तिरेधि यतो यतः समीहसे ततो नो उभयं पुरुषन्नाः प्रजाभ्यो अभयन्ना पशुभ्यः विश्वानि देव सवितदूरतानि पराशुवः यद्भद्रतन्नयाशुवः। ॐ शान्ति शान्ति सुशान्तिर्भवतु सर्वारिष्ट शान्तिर्भवतु सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। अपने आगे पीछे दाएं बाएं चारों दिशाओं में जल। ओम अद्य नमः परमात्मने तमेयुगे वर्तमानुगे भारतवर्षे नैषधराष्ट्रे बौद्धाय अवतारे रामराज्ये अमुक पुण्य क्षेत्रे जौनपुर जनपद अंतर्गते जसपुरा नामना ग्रामे संवत 2078 वैशाख मासे शुक्ल पक्षे तृतीया तिथौ शुक्रवासरे मिथुन राशि ग्रहेषु सत्सु एवं ग्रह गुण विशेषण विशिष्टयाम शुभ पुण्य समये भगवान निषाद राज पूजनम तिलकोत्सव कार्येषु सिद्धाम लोक कल्याणाम आत्म कल्याणाम उज्ज्वल भविष्य कामना पूर्ति च शांति फल प्राप्ति काम कश्यप गोत्रो उत्पन्न अमुक नामनः पंचतत्व देवता कलशः निषाद राजः स्थापनं पूजनं च अहं करिष्ये। श्वेतवस्त्रं धारयति कर्म देशरासन निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। त्वमेव माता च पिता त्वमेव त्वमेव बन्धु च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव शर्मं मम देव देव। गजाननं भूतगणाधिसेवितं कपितजम्बुफलचारुभक्षणं उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वर पादपङ्कजम्। सर्वमंगल मांगल्ये शिवे सर्वार्थ साधिके शरणे त्र्यंबिके गौरी नारायणी नमस्तुते। ॐ शीतवातोषणं सन्तायां लज्जायां रक्षणं परं देह अलङ्कारणं वस्त्रं मत्तं शान्ति प्रयच्छ मे लोकलज्जा निवारिणे सुशोभितं वस्त्रं समर्पयामि। ॐ दिव्यं गन्धादयसु मनोहरं वारिलेपनं शक्तिदाता चन्दनं प्रक्रियन्तां मङ्गलं हल्दी सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं सुखदं कामदं चैव सिन्दूरं प्रगृह्यन्ताम्। पाँच बार लगा, पाँच बार। ॐ दिव्यं गन्धादयसु मनोहरं वाभिलेपनं शक्तिदाता चन्दनं प्रतिगृह्यन्तां मङ्गलं हल्दी सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं सुखदं कामदं चैव सिन्दूरं प्रतिगृह्यन्ताम्। ॐ सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं सुखदं कामदं चैव सिन्दूरं प्रतिगृह्यन्ताम्। ॐ शर्कराघृतसमायुक्तं मधुरं स्वादुम् उपस्थितम् उपहारं समायुक्तं नैवेद्यं समर्पयामि। ॐ सर्वपापमहरं गङ्गेयं स्वच्छजलं निषादपते वारं हिरण्यधनुसम्मुखे आचमनीयं जलं समर्पयामि। पैराट रोक दे। ॐ सर्वपापमहरं गङ्गेयं स्वच्छजलं निषादपते वारं हिरण्यधनुसम्मुखे आचमनीयं जलं समर्पयामि। ॐ सुगन्धिकाय वदनमान्नतगुणगन्धिनाः सुगन्धितनादमगन्धेन श्रीनिषादराजनस्य नमो नमः। गन्धसम्भारयुक्ते धूपे नादं सुगन्धितः वनस्पतयः समर्पयामि। ॐ लौङ्गलाची पुङ्गी फलं चूर्णादि संयुक्तं ताम्बूलं सुरपूरितम् एतत् गृहाण देवेश मम सौख्यं प्रवर्धय। लौङ्गलाची पुङ्गी फलं चूर्णादि संयुक्तं ताम्बूलं समर्पयामि। ॐ जलाधिपतं निषादराजं फलं परकल्पितम् अनुकम्पम् उपादाय प्रतिगृह्णातुमुत्तम ऋतुफलं समर्पयामि। ॐ शर्कराघृतसमायुक्तं मधुरं स्वादुमुपस्थितं पारं समायुक्तं मिष्ठानं समर्पयामि। आवाहनं न जानामि, न जानामि तवार्चनं, पूजा चैव न जानामि, क्षमस्व मेव परमेश्वरं। पूजाफलं समृद्ध्यर्थं दक्षिणा च तवागतं, तेन मे प्रीतः पूर्णाङ्कर मनोरथः। ऐसे ऐसे छील दीजिए, तीन बार कर दीजिए। ओम वराय नमः, वरचरणाभ्यां नमः। ओम वराय नमः, वरचरणेभ्यो नमः। ओम कस्तूरी तिलकं ललाटपटले वक्षस्थले वेणुकणे मङ्गलं भगवान् निषादराजः, मङ्गलं सौरिवीरकलभ्यः, मङ्गलं वासुवेदव्यासः, मङ्गलं भगवान्। फोटो ये ले ले। माला पकड़ के काट। मालवा पकड़ ले, फिर से फोटो खींच ले। गमछा टाओ। ये वाला आखिल है। हाँ, गमछा रख के टाल। हाँ। मङ्गलं। मङ्गलं भगवान् विषादराजः मङ्गलं शौर्यवीरकलभ्यः मङ्गलं महर्षि वेदव्यासः मङ्गलं भगवान् कश्यपः। ॐ साक्षात् वरं तुभ्यं सम्पद्ये। समाधि। अब यहीं को ले जाओ। ए विक्की विक्की। हाँ, अब उसको ले जा सकते हैं। नहीं ले जाओ। हाँ। दिया हाँ ले जाओ, देख कर ले जाओ बाहर। दोनों पक्ष भाई इधर देखो। एक कर ले जाओ, एक कर। कहाँ बजा बजा बजा।